श्रीभुवनेश्वरी खड्गमाला मन्त्रस्य ओमस्य श्रीभुवनेश्वरी खड्गमाला मन्त्रस्य श्रीप्रकाशात्मा ऋषिः गायत्री छन्दाः श्रीभुवनेश्वरी देवता हं बीजं ईं शक्तिः रं कीलकं श्रीभुवनेश्वरी पराम्बा प्रीत्यर्थे जपे विनियोगाः ऋष्यादिन्यास श्रीप्रकाशात्मा ऋषये नमः शिरसे गायत्री छन्दसे नमामुखे श्रीभुवनेश्वरी देवताये नमः हृदये हं बीजाय नमः गुहे ईशक्तये नमः पाद्यो रं कीलकाय नमः नाभो श्रीभुवनेश्वरी पराम्बा प्रीत्यर्थे जपे विनियोगाः नमः सर्वाङ्गे ध्यानम् स्मरेद्रविन्द्वाग्नि विलोचनां तां सत्पुस्तकां जाप्यां वटीं दधानां सिंहासनां मध्यमपत्रसंस्थां श्रीतत्त्वविद्यां परमपरमम्बा भजामि एवं सञ्चिते मन्त्री सर्वकामार्थसिद्धिदां तस्य हस्ते सदैवास्ति सर्वसिद्धिर्न संशयाः तादृश्यं खड्गमाप्नोति येन हस्तस्थितेन वै अष्टादशं महाद्वीपे सम्राट् भोक्ता भविष्यति मानसपूजां लं पृथ्वी तत्त्वात्मकगन्धं श्री अमृतेश्वर शिवसहिता श्रीभुवनेश्वरी पादुकाभ्यां नमः अनुकल्पयामि हे आकाशतत्त्वात्मकं पुष्पं श्री अमृतेश्वर शिवसहिता श्रीभुवनेश्वरी पादुकाभ्यां नमः अनुकल्पयामि यं वायुतत्त्वात्मकं धूपं श्री अमृतेश्वर शिवं सहिता श्रीभुवनेश्वरी पादुकाभ्यां नमः अनुकल्पयामि रं वहिं तत्त्वात्मकं दीपं श्री अमृतेश्वर शिवसहिता श्रीभुवनेश्वरी पादुकाभ्यां नमः अनुकल्पयामि वं अमृततत्त्वात्मकं नैवेद्यं श्री अमृतेश्वर शिवसहिता श्रीभुवनेश्वरी पादुकाभ्यां नमः अनुकल्पयामि सौं सर्वतत्त्वात्मकं ताम्बूलादि सर्वोपचारिणी मनसा परिकल्प्य श्री अमृतेश्वर शिवसहिता श्रीभुवनेश्वरी पादुकाभ्यां नमः अनुकल्पयामि ॐ गुह्याति गुह्यगोप्ति त्वं ग्रहानस्मन्ददण्डकृतं जपं सिद्धिर्भवतु देवी त्वत्प्रसादान् महेश्वरी मया कृतेन श्रीभुवनेश्वरी शुद्धशक्ति सम्बुधान्तमालामन्त्रजपानुष्ठानं श्री अमृतेश्वर शिवसहिता श्रीभुवनेश्वरी देवी अर्पणामस्तु अनेन मया कृतेन श्रीभुवनेश्वरी शुद्धशक्ति सम्बुधान्तमालामन्त्रजपेन श्री अमृतेश्वर शिवसहिता श्रीभुवनेश्वरी भगवती सुप्रसन्ना वरदा भवतु सर्वश्रीसद्गुरु परदेवता परब्रह्मणार्पणमस्तु ॐ शान्ता पृथिवी शिवम् अन्तरिक्षं ध्यो नो देव अभयं नो अस्तु शिवादिशा प्रदिशा उद्दिशो नपो विश्वताः परिपान्तु सर्वताः ॐ शान्तिः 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 श्रीरुद्रायमलोक्तं शान्तिस्तोत्रम् जयन्तु मातराः सर्वा जयन्तु योगिनागणाः जयतु सिद्धडाकिन्यो जयन्तु गुरवा सदा जयन्तु साधका सर्वे विशुद्धा कौलिकाश्च समयाचारसम्पन्नाः जयन्तु पूजकाः नरः आनिमध्यश्च सिद्धाश्च नन्दतो भैरवादयः
नन्दतो देवताः सर्वे सिद्धविद्याधरादया ये चान्माय विशुद्धाक्ष मन्त्रिणाः शुद्धबुद्धया सर्वानन्दहृदया नन्दतो कुलपालकाः नन्दतो अनीमा सिद्धा नन्दतो कुलसाधकाः इन्द्राद्या देवता सर्वे तृष्यन्तो वास्तुदेवताः सूर्यचन्द्रादयो देवा तृष्यन्तो मम भक्तिताः नक्षत्रत्राणी ग्रहयोगाकरणारश्ययश्ये तृषन्तो पितरा सर्वे मासा संवत्सरादयः खेचरा भूचरश्चैव तृष्यन्तो मम भक्तिताः अन्तरिक्षचरा ये च ये चान्ये देवयोनयः सर्वे ते सुखिनो यान्तो सर्पानद्याश्च दक्षिणः पाशवाः स्थावरा चैव पर्वता कन्दरा गुहा ऋषयो ब्राह्मणाः सर्वे शान्ति कुर्वन्तु मे सदा तीर्थानि बहुप्रसिद्धा ये चान्ये पुण्यभूमयाः वृद्धाः पतिव्रता यास्ता शान्ति कुर्वन्तु मे सदा शिवं सर्वत्र मे चास्तु पुत्रदाराधनादिषु राजानः सुखिनः सन्तु मित्राः नन्दतु मे सदा साधकाः सुखिनः सन्तु शिवं तिष्ठतु सर्वदा शुभा मे वन्दिता सन्तु मित्रा तिष्ठन्तु पूजकाः श्रीरुद्रयामलोकोक्तं शान्तिस्तोत्रं शुभमस्तु।